ज्यायसी चेत्कर्मण्यस्त्य मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मा नियोजयसि केशव। व्यामिश्रणेव वाक्येने बुद्धि मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साहाना कर्मयोगेन योगिनाम्। न कर्मण्यमनार मा नैष्कर्म्य पुरुषो श्रुते न च संन्यसनादेव सिद्धि समधिगच्छति। न हि कच्चित्क्षणमपि जातुतिष्ठत्य कर्मकृत्। कार्यते ह्यवश कर्म सर्व प्रकृतिजैर्गुणे। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियान्विमूढात्मा मिथ्याचारं स उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभेतेऽर्जुन कर्मेन्द्रियं कर्मयोगमसक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च तेन प्रसिद्ध्यदकर्मणः। यज्ञार्थात् कर्मण्योऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थकर्म कौन्तेय मुक्तः समाचर। सह यज्ञा प्रजा सृष्टा पुरोवाच प्रजापतिः अनेन प्रसविष्य ध्वमेश ओस्त्विष्टका मधुक। देवान्भा वयतानेन ते देवा भावयन्तुः परस्परं भावयन्तः श्रेयं परमवाप्स्यथ। इष्टाभोगानि ओ देवा दास्यन्ते यज्ञभावितां तैर्दनान् प्रदायोभ्यो यो भुङ्क्ते स्तेन एव स। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः। भुज्यते ते त्वघं पापा ये पचन्त्यात्मकारणात्।